श्री राम रक्षा स्तोत्रम अस्य श्री राम रक्षा स्तोत्र मंत्रस्य बुध कौशिक ऋषि श्री सीता रामचंद्र देवता अनुष्टुप छंदः सीता शक्तिः श्रीमान हनुमान कीलकम् श्री राम रामरक्षास्तोत्र जपी विनियोगः ध्यानं ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासोवसानं नवकमलदलस्प्रनेत्रं प्रसन्नं वामाङ्कारूढसीतामुखकमलमिललोचनम् निराधाभं नानालङ्कारदीप्तं दधतुमुरुजटामण्डलं रामचन्द्रम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलशामम् रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं सासी तूणधनुर्बाण पाणिं नक्तचरान्तकं स्वलीलया जगत्रातुं आविर्भूतमजं विभुम् राम रक्षापठेत्प्राज्ञः पापग्नि सर्वकामदां शिरो मे राघवः पातु भालं दशरथात्मजः कौशल्ययो दृशो पातु विश्वामित्रप्रियः श्रुती घ्राणं पातु मखत्राता मुखं सौमित्रवत्सलः जिह्वां विद्यानिधि पातु कण्ठभरतवन्दितः स्कन्दौ दिव्यायुधपातु भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं सीता जामद्यज्ञजित् मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशकटिपातु सत्थिनीहनुमत्प्रभु उरुरघुत्तमः पातु, पातु रक्षकुलविनाशकृत् जानुनी सेतु कृत्पातु जङ्घे दशमुखान्तकः पादौ विभीषणशीदः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षां यः सुकृती पठेत् स चिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतल व्योमचारिणश्चद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो नािप्यते पापैः भुक्तिं मुक्तिं च विन्दति जगज्जैत्रकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारय करस्थः सर्वसिद्धयः वज्रपञ्जरानामिदं यो रामकवचं स्मरेत् अव्याहाताज्ञः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने रामरक्षामिमां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणां विरामः सकलपदाम् अभिरामस्त्रिलोकानां रामः श्रीमान् स नः प्रभु तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ फलमूलाशिनौ दान्तौ तपसौ ब्रह्मचारिणौ पुत्रौ दशरथस्येतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षकुलनिहन्तारौ त्रायितां नो रघु उत्तमौ आत्तसज्ज धनुष वक्ष्याशुगनिषङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणा वग्रतः पथि सदैव गच्छतां कवची खड्गी चापबाणधरु युवा गच्छन्मनोरथा नश्च रामः पातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणा अनुचरो बली काकस्तुस्थः पुरुषः पूर्णः कौशल्येयो रघोत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् प्रमेय प्राक्रमः इत्येतानि जपन्नित्यं नित्यं तः श्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न सञ्चयः रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामाभिर्दिव्यैर्न ते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरम् सीतापतिं सुन्दरं काकूत्स्थं करुणार्णवं गुणनिधं विप्रिये धार्मिकं राजेन्द्रं सत्यसन्धं दशरथातनयम् श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिम् रामाय रामभद्राय रामचन्द्राय विधसि रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम, श्री राम राम, राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणो मनसा स्मरामि श्रीरामचन्द्रचरणो वचसा गृणामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जानी नैव जाने ने वजाने न जाने दक्षिणे लक्ष्मणो यस्य वामी च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तम् श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यं वेगं जितेन्द्रियं बुद्धिमतां वरिष्ठिं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कुजन्तु राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामापहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनं भवबीजानाम् अर्जनं सुखसम्पदाम् तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता चमू रामाय तस्मै नमः रामान्नास्ति परायणम् परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम रामेती, राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामावरानने इति श्रीबुधकौशिकमुनिविरचितम् श्रीरामरक्षास्तोत्रं सम्पूर्णम्